गणपतिगं भवामहे कविं कवीनामुपमस्तवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनसन्मन्नोदभिषे दशादनं विनो देवे सरस्वती भाग्यभिर्भाजनेन देवेनामविप्रजवतो महागणाधिपतये नमः महासरस्वत्यै नमः आदित्याय च सोमाय मंगलाय बुधाय च गुरुसुकृतनेभ्यश्च राहवे केतवे नमः आदित्याय नवानां ग्रहाणां देवताभ्यो नमः देवदेवताभ्यो नमः नमस्कारान् समर्पयामि आगमार्थं अभ्यंतरस्य पुंडरीकाक्षाय नमः नेत्राग्न्याय केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः नारायणाय नमः दामोदराय नमः शंकरजनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः रोहिण्याय नमः नरसिंहाय नमः चिताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णब्रह्मणे नमः उन्निषन्तो बोधविजाचार्य देवं भरताय तेषां हृदयेन ब्रह्मगणमारुतं भोः ओं भुवः ओं तमः ओं महः ओं यदः ओं तपः ओं दशं ओं दशर्वरेणेन भगवो देवस्य धीमहि धियो यो नः प्रचोदयात् मा भोज्योतिरसंतं ब्रह्मभोद्भुतं भगवद्विज्ञाय भगवत्यैतर्यानं सुरे सोमने मुहूर्ते श्रीमहाविष्णुः राज्ञयः प्रवर्तमानसद्य ब्रह्मणः विदेवराधे चतुरः कल्पवृगसन्नमन्तरे कलियुगे ब्रह्मादे निबोधिते भगवते भगवन्ने मेलः दक्षिणदिग्भागे श्रीशैलेश्वराय दिग्भागे महानद्य मध्यदेशे भागवतसंदोषे देवी पोषं देवता पार्थतो भगवतो वसुदेवतमने महारुचिनायनाचार्येण संवत्सरे उत्तरायणेश्वराः परायणे एव श्रुतो श्रावणमासे श्रावणमासे एकमपक्षत्रियायां वासरावासस्तु भवतिवासरे भवतिष्ठायां प्रयतो श्रीमान् गोत्रस्य नामधेयस्य यजमानस्य सनातनगोत्रस्य राकेश नामधेयस्य जन्मदिनसमये श्री देवी पोषमदेवता संपूर्ण अनुग्रहराशिद्वारा संपूर्ण आयुः आरोग्यराशिद्यर्थं देवी पोषमदेवता संपूर्ण विकटाशिद्यर्थं यजमानस्य गोत्रस्य नामधेयस्य गौतमगोत्रस्य भोगिभुजङ्गमणिनामाचार्यनामधेयस्य सहकुटुम्बानां गाजपुरोधस्य दुर्गापणिकुमारनामधेयस्य सहकुटुम्बानां कौण्डिन्यवदस्य निरञ्जननामधेयस्य सहकुटुम्बानां भेदावनोदस्य वेङ्कटरमणनामधेयस्य अरुणनामधेयस्य फल्गुनी नामधेयस्य सहकुटुम्बानां रामानुजस्य सन्दीपनामधेयस्य श्रावणीनामधेयस्य श्रेयांसायीनामधेयस्य सहकुटुम्बानां बाहुधरसोत्रस्य प्रभादेवीनामधेयस्य कृतिकानक्षत्रः देवनामधेयस्य तानक्षत्रः शैलजानामधेयस्य पितानक्षत्रः श्रुतीनामधेयस्य हस्तानक्षत्रः श्राव्यानामधेयस्य आश्लेषानक्षत्रः सहकुटुम्बानां कौण्डिन्यसोत्रस्य वेङ्कोपरनामधेयस्य कृतिकानक्षत्रः तपन्ना सरस्वतीनामधेयस्य मघानक्षत्रः हर्षानामधेयस्य उत्तराभाद्रानक्षत्रः दिविजानामधेयस्य मूलानक्षत्रः सहकुटुम्बानां यजमानस्य गोत्रस्य नामधेयस्य भारद्वाजस्य गोत्रस्य शशिधर वरप्रसादनामधेयस्य सरोजिनीनामधेयस्य सहकुटुम्बानां रामगोत्रस्य मल्लयनामधेयस्य नागमणिनामधेयस्य वंशेनामधेयस्य सहकुटुम्बानां बालकुलगोत्रस्य वेङ्कटरमणारेड्डिनामधेयस्य श्रीदेवीनामधेयस्य साईमनस्यनामधेयस्य साईमनोज्ञानामधेयस्य सहकुटुम्बानां कश्यपगोत्रस्य चन्द्रकान्तनामधेयस्य नितिन्नामधेयस्य शैलानामधेयस्य सहकुटुम्बानां यजमानस्य नागलगोत्रस्य निर्माणनामधेयस्य सुनीतानामधेयस्य सहकुटुम्बानां यजमानस्य श्रीपनोगोत्रस्य महिपालरेड्डिनामधेयस्य मञ्जुलानामधेयस्य ऐश्वर्यनामधेयस्य कवितानामधेयस्य सहकुटुम्बानां पुरकरगोत्रस्य लक्ष्मणनामधेयस्य चन्द्रकलानामधेयस्य दिव्यानामधेयस्य नव्यानामधेयस्य सरितानामधेयस्य बाहुनामधेयस्य मणिकण्ठनामधेयस्य सहकुटुम्बानां यजमानस्य ब्रह्मर्षिगोत्रस्य मधुर्नामधेयस्य कल्याणीनामधेयस्य चितानामधेयस्य ऋतिकानामधेयस्य सहकुटुम्बानां यजमानस्य मोरकुलगोत्रस्य सुब्रह्मण्यनामधेयस्य राजलक्ष्मीनामधेयस्य कृष्णानामधेयस्य रजनीकुमारनामधेयस्य साईकुमारनामधेयस्य साई वैष्णवीनामधेयस्य सहकुटुम्बानां वसुदेवस्य वसिष्ठगोत्रस्य महारुचिगोत्रस्य कुमारस्वामीनामधेयस्य राजेश्वरीनामधेयस्य साईदिनेशनामधेयस्य श्रवणीनामधेयस्य श्रीहानामधेयस्य साई राकेशनामधेयस्य सहकुटुम्बानां सम्पूर्णयुक्तासञ्चितयजमानस्य नागस्य गोत्रस्य शान्तिस्वरूपानामधेयस्य प्रवादीनामधेयस्य यान्नामधेयस्य सहकुटुम्बानां यजमानस्य रविकुलगोत्रस्य चन्द्रमौळीनामधेयस्य उग्रादेवीनामधेयस्य पृथ्वीनामधेयस्य सुषमानामधेयस्य निर्वीनामधेयस्य सहकुटुम्बानां यजमानस्य भारद्वाजगोत्रस्य सुब्रह्मण्यनामधेयस्य ज्येष्ठानक्षत्रः आपन्नानामधेयस्य कृतानक्षत्रः विश्वासनामधेयस्य उत्तराषाढनक्षत्रः अभिनवनामधेयस्य आश्रमनक्षत्रः सहकुटुम्बानां यजमानस्य आरुषगोत्रस्य राममोहननामधेयस्य अमितानामधेयस्य रिजन्नामधेयस्य सहकुटुम्बानां कौण्डिन्यनामधेयस्य मुख्यशेषनामधेयस्य सोनीनामधेयस्य विकासनामधेयस्य अभिषेकनामधेयस्य सहकुटुम्बानां यजमानस्य
पशुपुनेटिपुत्रस्य अशोककुमारनामधेयस्य शारदानामधेयस्य हरीशनामधेयस्य विक्रोर्यानामधेयस्य धियानामधेयस्य पप्पूनामधेयस्य सहकुटुम्बानामधेयस्य कौण्डिन्यपुत्रस्य कनकराजनामधेयस्य सीतानामधेयस्य ऋत्विकानामधेयस्य साईरक्षितानामधेयस्य सहकुटुम्बानामयजमानस्य सनातनपुत्रस्य कृष्णनामधेयस्य उमादेवीनामधेयस्य सत्यप्रकाशनामधेयस्य चैतन्यानामधेयस्य सहकुटुम्बानां दामोदरपुत्रस्य वेङ्कटरमणानामधेयस्य लक्ष्मीनामधेयस्य सहकुटुम्बानां भुवनस्य पुत्रस्य वंशीकृष्णामधेयस्य हिमजानामधेयस्य सहकुटुम्बानां निरुपपुत्रस्य रवीन्द्रनामधेयस्य सुभाषनामधेयस्य निहारिनामधेयस्य कार्तिकारेड्डिनामधेयस्य सहकुटुम्बानां गोपालनाथपुत्रस्य चन्द्रमूर्तिनामधेयस्य उत्तराषाढनक्षत्रः विशालीनामधेयस्य अश्विनीनक्षत्रः सहकुटुम्बानां यजमानस्य भारद्वाजस्य विनोदकुमारनामधेयस्य शोभानामधेयस्य करिष्मानामधेयस्य कञ्चननामधेयस्य सहकुटुम्बानां यजमानस्य मुच्चम्पेडगोत्रस्य श्रीनिवासनामधेयस्य कवितानामधेयस्य सिद्धार्थनामधेयस्य सहस्रनामधेयस्य सरोजिनीनामधेयस्य भाग्यनामधेयस्य सहकुटुम्बानां वेणोल्लगोत्रस्य माधवीनामधेयस्य सहकुटुम्बानां योगोत्रस्य शङ्करय्यनामधेयस्य पद्मावतीनामधेयस्य गङ्गाधरनामधेयस्य माधवीनामधेयस्य साई श्रेयनामधेयस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य रङ्गयगौडनामधेयस्य मङ्गम्मानामधेयस्य साईरामनामधेयस्य तुलसीनामधेयस्य सहकुटुम्बानां यजमानस्य कौण्डिन्यगोत्रस्य अनिलगौडनामधेयस्य महेश्वरनामधेयस्य दाश्विनामधेयस्य भाग्यलक्ष्मीनामधेयस्य सहकुटुम्बानां पालकुलगोत्रस्य महेन्द्रनामधेयस्य गीतानामधेयस्य ऋषिकृतिनामधेयस्य सहकुटुम्बानां यजमानस्य नागरगोत्रस्य भानुमूर्तिनामधेयस्य पुष्पलतानामधेयस्य भानुमूर्तिनामधेयस्य श्रवणानक्षत्रः पुष्पलतानामधेयस्य हस्तानक्षत्रः रविकुमारनामधेयस्य स्वाधीनक्षत्रः सहकुटुम्बानां नागेश्वरगोत्रस्य मोहनगौरनामधेयस्य अनुराधानामधेयस्य कृतिकानक्षत्रः साई कृतिकानामधेयस्य हस्तानक्षत्रः महिपालगोत्रस्य सहकुटुम्बानां महिपालगोत्रस्य वेङ्कटरामय्यनामधेयस्य ज्येष्ठानक्षत्रः कल्याणनामधेयस्य पुनर्वसुनक्षत्रः सहकुटुम्बानां नागेश्वरगोत्रस्य हर्षानामधेयस्य कृतिकानक्षत्रः तेजस्विनामधेयस्य ज्येष्ठानक्षत्रः मायिरानामधेयस्य हस्तानक्षत्रः सहकुटुम्बानां यजमानस्य गौरमगोत्रस्य प्रसादनामधेयस्य सङ्गीतानामधेयस्य संजनानामधेयस्य संजनानामधेयस्य सहकुटुम्बानां यजमानस्य उण्डालगोत्रस्य हरिकृष्णानामधेयस्य सहकुटुम्बानां यजमानस्य चरणगोत्रस्य वेणुगोपालनामधेयस्य उमादेवीनामधेयस्य हर्षवर्धननामधेयस्य हरिवर्धननामधेयस्य सहकुटुम्बानां यजमानस्य दुर्गलगोत्रस्य दयानन्दयादवनामधेयस्य वरलक्ष्मीनामधेयस्य नागराजनामधेयस्य भानुसुमन्नामधेयस्य सहकुटुम्बानां सम्पूर्ण आयुः आरोग्यता सम्पूर्ण अनुग्रहसिद्धिद्वारा अष्टैश्वर्यप्राप्त्यर्थं श्रावणमासपर्यन्तं नित्य कुङ्कुमार्चनार्थं महालक्ष्मी महाकाली महासरस्वती देवता स्वरूपी श्री देवी पूजन देवता महालक्ष्मी देवी नमः ध्यान आवाहन षोडशोपचारपूजा च अभिषेक कुङ्कुमार्चनं करिष्ये ओम कलशाराधना करिष्ये आकलसे गन्धं निक्षिप्य आकलसे अक्षतान् निक्षिप्य आकलसे पुष्पान् निक्षिप्य आकलसे हरिद्रान् निक्षिप्य कुङ्कुमान् निक्षिप्य कलशस्य उपरि हस्तं निधाय कलशस्य मुखे विष्णुकण्ठे रुद्रसमासुतः मूले रुद्रसुतो ब्रह्ममध्ये मातृगणासुतः क्षौतिसागरः सर्वे सप्तदीपावसुन्धरः ऋग्वेद यजुर्वेद सामवेद अथर्वणङ्गैः सर्वे कलशासुतः गङ्गैर्यमुनैः गोदावरी सुन्दरकाव्ये जलस्मिन् सन्निधिङ्गलकलशोदकेन देवं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य पूजा द्रव्याणि सम्प्रोक्ष्य स्थलानि सम्प्रोक्ष्य अनन्तरे महागणपते नमः ओम एकदन्तं चतुर्हस्तं भासमङ्कुशधारिणं मृदं च वरदं हस्ते दुर्भाणं मोषकध्वजं रक्तं लम्भोदं गोपकर्णकं वट्टवासनं रक्तगन्धानुयुक्ताङ्गं रक्तपुष्पैर्पूर्णं भक्तानुकम्पदं देवं देव्यारोचकम् आविर्भूतं च सृष्ट्यावो भूते पुरुषात्मं जीवं जायते योनित्यं सदाति योगिनां वरः नमो राघवतये नमो गणपतये नमो प्रभुपतये नमस्ते सुलं भवतराय एकदन्ताय वेगनविनाशनाय तुलसीदाय वरदमूर्तये नमः श्रीमन्महागणपतिदेवताभ्यां प्रार्थना नमस्कारान् समर्पयामनन्तरे श्रीमात्रे नमः ओं लक्ष्मीं श्रीरसंकृतायतनयां श्रीरङ्गधामेश्वरीं दासे भवतुमस्तेमन्तां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षरदैवद्ब्रह्मेण गङ्गाधरां त्रैलोक्य कोटिम्बनिन्दन्तां वन्देमुकुन्दप्रियां शुद्धलक्ष्मीं मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी गुरुलक्ष्मी च प्रसन्नां सर्वदा वराङ्गरूपादपेन्द्राङ्गरिवन्दे कमलासनस्तां राधाकोटिप्रभावनेत्रां विजयकुम्भां जयतिसुतन्त्रमङ्गलमाङ्गल्ये त्र्यम्बके देवी नारायण नमस्ते श्रीमात्रे नमः श्री देवी उपसंदेवताभ्यो नमः ध्यायामि आवाहयामि नवरत्नमातां हृदे अक्षतानि समर्पयामि श्रीमात्रे नमः पादयोः
महेरणाय चक्षसे योगस्वरमोरधस्य भागे देहनः वसुदेव माधवस्मा अरण्यमम्बोय सक्षियाजनदा आप जनयदाजनः श्रीमात्रे नमः देवी पोतमदेवतां नमः ॐ जनवेदसे नमः मसोमरादि जनोविदः भेदः तनः दुर्गाणि विस्मानादेव सिन्धुरिदात्यग्ने ता भगवन्नान् प्रसादनं जम्पय रोचनीं कर्म फलेषु पुष्टाम् दुर्गां देवीकं शरणमहाप्रपद्ये सुतरदसे नमः अग्रे पंबालयानव्य अस्मादस्य भरतु दुर्गाणि विस्वाः ओ सर्वद्वे बहुलान उर्वे भवान् लोकायनं याजनं विस्वानिनो दुर्गः जातवेदसिन्धन्ननावादसादिवर्षे अग्ने अतिमन् मनसा गुणानो अस्माकं गोचरिता धनूना प्रधनादितकं सहमानमग्रमग्निकं प्रेमपरमासहस्राद सनापद दुर्गाणि साक्षामद्देवोदुर्धात्मग्ने रत्नाशिकमेषो धरेदिनाथ अवतारं यशस्से पञ्चाग्ने तलमं प्रयत्वा संध्यञ्च भगवाय विश्वा रोभिरजस्तमयजानिषक्तं धमेन्द्र विष्णानि सञ्चरेम नागस्य पुष्पं विसम्प्रदानो वैष्णवेन लोके वादयन्ताम अत्याजनादि विद्महे कन्याकुमारधीमहे तन्नो दुर्गे प्रचोदयात् ॐ शान्ति शान्ति शान्तिः हिरण्यवर्णमरणेन्द्रवल्लभजस्तजां चन्द्रां निर्मये लक्ष्मीं जातवेदं ममावः तां भावा जातवेदो लक्ष्मीमुपगामिने श्यामलजं विद्यानि कामस्तं पुरुषानहं रोभर्वामृतमध्यामस्तिनाथ प्रबोधनेम यं देवे मुपपये निर्मादेशताम हंस अस्ताम हन्य प्राकारा महात्रांतं चन्द्रस्तां धर्मयन्त्यम परमेशतां ब्रह्मवर्णां ताम्योपये श्रियं इंद्रां प्रभातां यथा धन्त्यम ये लोके देवितं धारां तां वर्तनेमं सर्वमवृत्य रक्षन् तांतामिने आदित्यवन्नेन वसों जातो वनतस्व विश्वोदुल्लः तस्य पदान्तमसानन्द भाग्यान्तराय कार्या अलक्ष्मेः उपैर्मां देवतक कीर्तिपरिणाथ प्रादुर्भावदोषराशयत्मकेतोदधात्मे दुभाषावलाङ्केताम् अलक्ष्मेर्नाशयाम्यः अभोवनमसमृद्धञ्च सर्वानन्दमेघादो चन्द्रद्वारान्तराधुषानित्यपुष्टाङ्करिजनेः ईश्वरयन्त्रभूतानन्दाम्योपहेश्रियम् श्रीर्मे भजत लक्ष्मीर्मे नसद मनसकामना भोजं वाचसत्यमधीमहे ततो नामरूपन्दस्य वै श्रीरामित प्रथमेन प्रजा भवतामि सम्भवगतम श्रीं भाद्रमे वदे माताकुतुमालनेम आपसजतसिद्धाने जिग्रेदोसमेग्रह विधेवं मातं श्रीं भाद्रमे वदे आद्रां पुष्करणे प्रश्नसुवर्णां निर्माणे सूर्यां निर्मये लक्ष्मीं जातवेदमावः आद्रां यज्ञेन यस्य विगलाकुतुमालने इन्द्रां निर्मये लक्ष्मीं जातवेदमावः तां भावा जातवेदो लक्ष्मीमुपगामिने यस्यां हिरण्यं विभवति कवोदास्यस्मां सन्ध्याजं पुरुषाणां यस्य च प्रयोगोत्रा जीयादाजमुनः जय पंचदत्तजलिकामसंज भेद आनंद कथम सैवातिक्रेत दिविस्तदा अजय श्रेष्ठ प्रदासयं श्रीदेवदेवदा प्रकारणे पतोल पद्माक्षी प्रसंभवे पद्माक्षी यदजलभाम्या हसदाय च गोधाय धनधाय महाधने धनं मे कृता देवं तव काम्यासते शतकोदरन्दान्यमस्ताजावगोद अजानां भवत्माता आयुर्वन्दं करोत्मां इन्द्राभां लक्ष्मीसानं दुर्याभां महेश्वर्यं चन्द्रसूर्याग्ने सर्वाभां श्रीमहालक्ष्मीर्वासने धनमग्नं धनं भाय धनं सौर्यधनं मधुः धनमिन्द्र बृहस्पतिर्वर्णं धनमस्तुते वैनते यशोमं विभतोमं विभतपुत्रः सौमन्धनस्य स्वामिनाम यन्दुधां स्वामिने मकरोदादिवा सजन्दलाभनाथ भावते भवन्यकल्पन्यानां भक्तानां श्रीसोक्तं जपे सदा वर्जं हृदय विभागतिपत्रसज्जितः रोहं सर्ववेदान्तं ब्रह्मतिशोआदिः अत्माप्रिय पद्मनास्ते पद्मालय धरायुधाक्षे विश्वप्रिय विष्णुमनोनकोदे पद्माल मैसन्निधस्व यासा पद्मासनस्ता विपुलगणितलीपुत्रपुत्रायुधाक्षे गम्भीरा उत्तना विस्तारधर्मितात्मं स्तोत्रय्याः अक्षय द्रव्यगितले मणिगर्गते स्वामिताः कुम्भये नित्यं सर्वहस्ता मम वसतु गृहे यजमानस्य सतु गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूत ఒక జాకెట్ పీస్ 4 ముక్కలు చేసి తీసుకోండి ఓ ముక్క తీసుకురండి చూడమని రోజుకో ముక్క लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतमस्य फलितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षरब्धैवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यपुरकरं सत्तां मन्दिरं कुन्दप्रियां उत्तरलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी श्यामप्रसन्नां हसनोदय राङ्गगोपालप्रेमित्रां बालाघकोटिप्रभामणेत्रां भजेयं पां जयतिश्रद्धां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके धन्ये त्र्यम्बके नारायण नमोस्तुते महालक्ष्मी विद्महे विष्णुपत्नी
विद्महे तन्नो लक्ष्मी प्रचोदयात् श्रीमात्रे नमः देवी पोषमदेवताभ्यो नमः शुद्धोदकस्नानं फलोदकस्नानं समर्पयामि पुनः शुद्धोदकस्नानं समर्पयामि श्रीमात्रे नमः श्री महालक्ष्मी महाकाली महादेवता स्वरूपे देवी पोषमदेवताभ्यो नमः स्नानं समर्पयामि अभिषेकं समर्पयामि जय पोषमदेवता पवित्रेण पुता सूर्यसरस्वते पुष्पं समर्पयामि ओम दुर्गाय नमः शिवाय नमः महालक्ष्मी नमः महागौरी नमः चंडिकाय नमः सर्वज्ञाय नमः सर्वलोकेशाय नमः सर्वकर्मफलप्रदाय नमः सर्वधर्मजाय नमः पुण्याय नमः देवजाय नमः योगिजाय नमः भोगजाय नमः निर्गुणाय नमः आधारशक्त्याय नमः निर्गुणाय नमः निरहंकाराय नमः सर्वकर्ममदन्याय नमः सर्वलोकप्रियाय नमः भाग्याय नमः सर्वविद्या देवताय नमः पार्वत्याय नमः देवमात्रे नमः मनीषाय नमः विंध्यवासिन्याय नमः देववत्याय नमः महामात्रे नमः कोटिसौत्याय समप्रभाय नमः देवताय नमः वन्यरूपाय नमः सदैवजाय नमः वन्दरूपिणे नमः गुणसर्याय नमः गुणमत्याय नमः गुणसर्वजिताय नमः कर्मज्ञानप्रदाय नमः कान्ताय नमः सर्वसन्मार्गाय नमः धर्मज्ञानानन्दनुष्ठाय नमः सर्वकर्मजिताय नमः साङ्कर्याय नमः सर्वमय नमः सन्ताय नमः चतुर्भुजाय लोकनाय नमः विजयाय नमः जयाय नमः भूमिकाय नमः जानन्दाय नमः जलपुरिताय नमः सहस्राय नमः सहस्रमुजाय नमः नित्याय नमः शुभाय नमः दुर्गावस्तकाय नमः भारताय नमः ब्रह्मचाय नमः कल्पाय नमः कराय नमः कुशविघ्नाय नमः राम्याय नमः नारायणाय नमः रुद्राय नमः चिदाम्बुस्ताय नमः ज्येष्ठाय नमः इंद्राय नमः महामाय नमः देशसविताय नमः ब्रह्माण्ड समताय नमः कामिन्याय नमः कमलाय नमः कात्याय नमः कालातीताय नमः कालसंहाराय नमः जगदीशाय नमः योगम्याय नमः योगविजयाय नमः तपस्विन्याय नमः ज्ञानरूपाय नमः निराकाराय नमः भक्ताभिः सुप्रदाय नमः भूतात्मकाय नमः भूतमात्रे नमः भूतेशाय नमः भूतराज नमः सदानादिमतिकताय नमः षडाधाराधिपतिन्याय नमः भूताय नमः शुभाय नमः शुभ्राय नमः सूक्ष्माय नमः मात्राय नमः विराटाय नमः निर्मलाय नमः निर्जलाय नमः नित्यानन्दाय नमः हराय नमः पराय नमः सर्वज्ञानप्रदाय नमः अनन्ताय नमः सत्याय नमः धर्मगुरुविने नमः प्रधान्य नमः श्री देवी पोषमदेवताभ्यो नमः ओम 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 प्रकृत्यै नमः सुकृत्यै नमः विद्याय नमः सर्वभूतश्रोताय नमः श्रद्धाय नमः प्रभुत्यै नमः श्रद्धेय नमः परमात्मने नमः भात्यै नमः पद्मालयाय नमः पद्माय नमः सुजयाय नमः स्वाहाय नमः स्वधाय नमः सुधाय नमः धन्याय नमः अन्नाय नमः लक्ष्मीय नमः नित्युष्टाय नमः धावल्यै नमः आदित्याय नमः आदित्याय नमः आदित्याय नमः वज्राय नमः वत्साय नमः कमलाय नमः कान्ताय नमः कामाक्षी नमः सुदर्शनाय नमः रुद्राय नमः भद्राय नमः हरिद्राय नमः सत्याय नमः वज्राय नमः भोगनाथं धर्मये नमः करुणाय नमः लोकमात्रे नमः कपयां गुरुनाथं गुरुनाथं गुरुनाथं
నారాయణ